त्वया ततं विश्वमनन्तरूपा वायुर्यमोऽग्निर्वरुणः प्रजापतिस्त्वं प्रपितामहस्य नमो नमस्तेऽस्तु सहस्रकृत्वाः पुनन्दभूयोऽपि नमो नमस्ते नमः पुरस्तादर्थोस्तसस्ते नमस्तेऽस्तु सहस्रकृत्वाः अनन्तवीर्यामितविक्रमस्त्वं सर्व
Madheswari. Ayo. Impera kami pergi. Yes. Terus kan. Repeat. Tasmai Shri Guruve Namaha. Om Shuklam Om Shri Krishna Parabrahmane Namaha. Srimad Bhagavad Gita Adadekadasodhyayah. Arjuna Uvacha Agyakine Bhaganugrarupo Namosute Deva Varaprasida Vijñātumicchāmi Bhavantamatyam Nahi Prajanāmi Tava Pravrutte. Sri Bhagavanuvaca Kalosmi Lokacchaya Krut Pravruddho Lokan Samartum Pravruttaha Krute Pitwana Bhavishyanti Sarve Eva Sthitaha Pratyalikesu Yogaha Tasmāca Muktishthaya Solabhasva Jitva Satrum Bhuksarajam Samrutam Mayaivaite Niyataha Purnameva Nimittamatram Bhava Sadhya Sachi Dronam Cha Bhishma
Meenakshi. Meenakshi. Right, Om Shri Krishna Parabrahmane Namah. Srimad Bhagavad Gita. Ekadasoऽധ്യായः. Vishvarupa Sandarshana Yogः. Arjuna Uvacha. Agyagimeko Bhavanuprarupo. Namostute Devavara Praseeda. विज्ञातुमिच्छामि भवन्तमाद्यं नहि प्रजानामि तव प्रवृत्तिं श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृद्धः ऋते विद्वां न भविष्यन्ति सर्वे एव स्थिताः प्रत्यनीकेषु योधाः तस्मात् उत्तिष्ठ यशो लभस्व जित्वा शत्रून् पूर्वराज्यं समृद्धं मयैवैते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाचि द्रोणं च भीष्मं च जयद्रथं च कर्णं तदा ज्ञानति योधवीरा सञ्जय उवाच एतत् श्रुत्वा वदनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं सगद्गदं गीतगीतः प्रणम्य अर्जुन उवाच स्थाने ऋषिकेश तव प्रकीर्त्या जगत्प्रविशत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च शुद्धसङ्गाः कस्माच्च तेनानमेरन्महात्मन् गरीयसे ब्रह्मणो व्याधिकर्ते अनन्तदेवेश जगन्निवास त्वमक्षरं सरसत्तत्परं यत् त्वमादिदेवः पुरुषः पुराणं त्वमस्य स्वस्य परं निदानम् वेदासि वेद्यं च परं च दानं त्वया ततं विश्वमनन्तरूपम् वायुव्यमोऽग्निर्वरुणः शशाङ्कः प्रजापतिस्त्वं प्रपितामहः च मुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादपृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व धन्यवादः Roshita.
జేతాసి గణేశపట్నం. Okay, class. Vidi. Capai, capai. Quanto vai? Wala ko din sa. Depende sa.
പേരാണ് ചെയ്യുക. തമിഴ്നാട് കൃഷി Sanjay
ఇష్టపడ్డామో నెక్స్ట్ దక్షిణ సైడ్ विश्वरूप संदर्शनयोगः अर्जुनोवाच आज्ञानितो नमो प्रसीद అర్జున ఉవాచ అంతేనా ఎంతమంది ఉన్నారు ప్రాక్టీస్ చేస్తుంది Namaste.
Anjali. Next. Nice to Zen. చెప్పండి. ओम श्री कृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता एकादशोऽध्यायः। श्री विश्वरूपसन्दर्शनयोगः। अर्जुन उवाच आज्ञाहि मे को भवानुग्ररूपो नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम्। श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृत्तो लोकान् समाहर्तुमिह प्रवृत्तः। कृते विद्वान् न भविष्यन्ति सर्वे एव स्थिताः प्रत्यनीकेषु योधः। तस्मात् समुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धम्। मय्यैवैते निहताः कृष्णमेव निमित्तमात्रं भव सव्यसाचिन्। द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योधवीरान् मया हतान् सन्त्यति मा व्यधिष्ठा। युद्धस्व जेतासि रणे सपत्नान्। सञ्जय उवाच एतत् श्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानकिरीटी। नमस्कृत्वा भूय एवाह कृष्णं सगद्गदं भीतभीतप्रणम्य। अर्जुन उवाच स्थाने ऋषिकेश तपः प्रतीत्या जगत्प्रहृष्यत्यनुरक्ष्यते च। रक्षांसि भीतानि विशोधयन्ति सर्वे नमस्यन्ति च सिद्धसङ्गाः। तस्माच्च तेन न मेरन्महात्मन् गरीयसे ब्रह्मणोऽप्याधिकर्त्रे। आनन्ददेवेश जगन्निवासा त्वमक्षरं सदसत्तत्परं यत्ते। त्वमादिदेवः पुरुषः पुराणः त्वमस्य विश्वस्य परं निदानम्। वेदासि वेद्यं च परं ददामः त्वया ततं विसवामनन्दरूपा। वायुज्ञमोक्तिर्गरुडशशाङ्कः प्रजापतिस्तवं प्रपितामहश्च। नमो नमस्तेऽस्तु सहस्रकृत्वः पुनश्च च भूयोऽपि नमो नमस्ते। नमः पुरस्ताददा पृष्ठतस्ते। नमोऽस्तु ते सर्व एव सर्वा। अनन्तवीर्यामितविक्रमस्वं सर्वं समाप्नोषि सतोऽसि सर्वः। हरि ओम्। Thank you. Next. G. Lakshmi. Baiklah. లక్ష